हरि ओं श्रीगुरुभ्यो नमः। श्री सीतालक्ष्मण भरत शत्रुघ्न हनुमत्समेत श्रीरामचन्द्रस्वामिने नमो नमः। श्रीमद् वाल्मीकिरामायणं सुन्दरकाण्डं त्रयत्रिंश सर्गः। हनुमत्सीतासंवाद उपक्रमः। सोपरीर्यद्रुमात्तस्मात् विद्रुमप्रतिमाननः विनीतवेषकृपणः प्रणिपत्योपसृत्य च तामब्रवीन्महातेज हनुमन् मारुतात्मजः शिरस्यञ्जलिमाधाय सीतां मधुरया गिरा कानुपद्मबलासाक्षी हृष्टकौशेयवासिनी द्रुमस्य शाखामालम्ब्य तिष्ठसि त्वमनन्दिते किमर्थं तव नेत्राभ्यां वारी स्रवति चोकजम् पुण्डरीकपलाशाभ्यां विप्रकीर्णमिवोदकं सुराणामसुराणां वा नागगन्धर्वरक्षसां यक्षाणां किन्नराणां वा कातुं भवसि शोभने कातुं भवसि रुद्राणां मरुतां वा वरानने वसूनां वा वरो राहे देवता प्रैवासिते किं नु चन्द्रमसाहीनां पतिता विभुतालयाद् रोहिणी ज्योतिषं श्रेष्ठा सर्वगुणान्विता का त्वं भवसि कल्याणे त्वमनिन्दितलोचने को वाद्वा यदि वा मोहाद् भर्तारमसि ते क्षणे वसिष्ठं कोपयित्वा त्वं नासि कल्याणरुन्धरी को नु पुत्रपिता भ्राता भर्ता वादे समृद्ध्यमे कस्माल्लोकादं लोकं गदा त्वमनुशोचसि रोदनादति निःश्वासाद् भूमि संस्पर्शनादपि न त्वां देवीमहं मन्ये राज्ञा स्वप्नावधारणाद् विञ्चनानि हि ते यानि लक्षणानि च रक्षये महिषी भूमिपालस्य राजकन्यासि मे मदा रावणेन जनस्थानाद् बलादपहृता इति सीता त्वमसि भद्रं दे तन्मा चक्ष पृच्छतः यदा हि तव वै दैन्यं रूपं चाप्यतिमानुषं तपसा चान्वितो वेषं त्वं राममहिषी ध्रुवं सा तस्य वचनं श्रुत्वा रामकीर्तनहर्षिता उवाच वाक्यं वैदेही हनुमन्दं ध्रुवासितं पृथ्व्यां राजसिंहानां मुख्यस्य विदितात्मनः स्नुषा दशरथस्याहं शत्रुसैन्यप्रमाधिनः दुहिता जनकस्याहं वैदेहस्य महात्मनः सीतेति नाम्ना चक्तोऽहं भार्या रामस्य धीमतः समाद्वादशतत्राहं राघवस्य निवेशने भुञ्जानामानुषन् भोगान् सर्वकामसमुद्धिनी तत्र त्रयोदशे वर्षे राज्ये नेक्ष्वाकुनन्दनम् अभिषेचयितुं राजा सोपाध्यायप्रचक्रमे तस्मिन् सम्प्रियमाणेषु राघवस्याभिषेचने कैकेयी नाम भर्तारं देवी वचनमब्रवीत् न पिबेयं न खादेयं प्रत्यहं मम भोजनम् एष मे जीवितस्यान्दो रामो यद्यपि शिच्यते यत्तदुक्तं त्वया वाक्यं प्रीत्या नृपति सत्तमा तच्चैन्यविदधं कार्यं वनं गच्छतु राघवः स राजा सत्यवाग्देव्याः वरदानमनुस्मरन् मुमोहवचनं श्रुत्वा कैकेय्या क्रूरमप्रियं ततस्तु स्थविरो राजा सत्यधर्मव्यवस्थितः ज्येष्ठं यशस्विनं पुत्रं रुदन् राज्यमयाचत स पितुर्वचनं श्रीमान् अभिषेकात् परं प्रियं मनसा पूर्वमासाद्य वाचा प्रतिगृहीतवान् दद्यान्न प्रतिगृहीन्न यान्न
ब्रूयात् किञ्चिदप्रियम् अभिजीवितहेतोर्वा रामासत्यपराक्रमः स विहायोत्तरीयाणि महार्गाणि महाशयाम् विसृज्य मनसा राज्यं जननीमां समादिशन् साहं तस्याग्रस्तूर्णं प्रस्थिता मनसारिणी न हि मे तेन हीनाय वासा स्वर्गेऽपि रोचते प्रकेवतु महाभागः सौमित्रेर्मित्रनन्दनः पूर्वजस्यानुयात्रार्थे द्रुमचीरैरलङ्कृतः ते वयं भर्तुरादेशं बहुमान्या दृढव्रताः प्रविष्टा स्म पुरा दृष्टं वनं गम्भीरदर्शनं वसदो दण्डकारण्ये तस्याहममितौ च सः रक्षसापहृता भार्यां रावणेन दुरात्मना द्वौ मासौ तेन मे कालो जीवितानुग्रहकृतः ऊर्ध्वं द्वाभ्यां तु मासाभ्यं ततस्त्यक्ष्यामि जीवितम् इति श्रीमद्रामायणे सुन्दरकाण्डे त्रयस्त्रिंश सर्गः हरे राम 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 हरे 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 कृष्ण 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 हरे हरे सर्वं श्रीकृष्णार्पणमस्तु।